ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। मन्त्राणाम् उच्चारणं कुर्मः। प्रथममन्त्रतः वल्याः पुरमेकादशद्वारम् पुरमेकादशद्वारम् अजस्यावक्रचेतसः अजस्यावक्रचेतसः अनुष्ठाय न शोचते अनुष्ठाय न शोचति विमुक्तश्च विमुच्यते विमुक्तश्च विमुच्यते। एतद्वै तत् एतद्वै तत् अंशः शुचिषत्वसुरन्तरिक्षसत् हंसस्तुतिषत्वसुरन्तरिक्षसत् होता वेदिषदतिथिर्दुरोणसत् होता वेदिषदतिथिर्दुरोणसत् नृषद्वरसत् ऋतषद्व्योमसत् वृषद्वरसद्व्योमसत् अब्जागोजारतजा अद्रिजारतं बृहत् ऊर्ध्वं प्राणमुन्नयति प्राणमुन्नयति अपानं प्रत्यगस्यति
अपानं अपानं प्रत्यगस्यति प्रत्यगस्यति मध्ये वामनमासीनं मध्ये मध्ये वामनमासीनं वामनमासीनं विश्वे देवा उपासते विश्वे विश्वे देवावासते देवावासते अस्य विश्रंसमानस्य अस्य अस्य विश्रंसमानस्य विश्रंसमानस्य शरीरस्थस्य देहिनः शरीरस्थस्य शरीरस्थस्य देहिनः देहाद्विमुच्यमानस्य देहाद् देहाद्विमुच्यमानस्य विमुच्यमानस्य किमत्र परिशिष्यते किमत्र किमत्र परिशिष्यते परिशिष्यते एतद्वै तत् एतद्वै एतद्वै तत् कथम् आत्मा देहः नास्ति इति स्पष्टतया अत्र निर्देशं करोति श्रुतिः। यतो हि अस्माकं सर्वेषामपि अनुभवः यदा मृत्युसमयः आगच्छति मृत्युकाले तदानीं पुरतः विद्यमानाः सर्वे एकैकं लक्षणं दृष्ट्वा सर्वान् सूचयन्ति। ये केपि अन्तिमदर्शनं कर्तुम् इच्छन्ति इदानीम् आगच्छन्तु पश्यन्तु। यदि कश्चन पुत्रः पौत्रः पुत्री पौत्री वा किञ्चित् दूरे अस्ति तर्हि आह्वयतु, शीघ्रं सः आगच्छेत्, दर्शनं कुर्यात्। यतो हि इतोपि बहु अधिकः कालः बहूनि दिनानि अस्य न सन्ति इति। द्वित्रिदिनाभ्यन्तरे गमनं भवेत् एवं ते सूचयन्ति। अन्यूनं वैद्याः सूचयन्ति एव, परन्तु ये प्राचीनाः अनुभविनः सन्ति ते अपि लक्षणानि विचिन्त्य वदन्ति, सूचयन्ति। एवं गते काले पुनः ते एव वदन्ति, इदानीं शीघ्रं मुखे गङ्गाजलबिन्दुं स्थापयतु, गङ्गाजलं स्थापयतु। गच्छन्नस्ति। कालान्तरे एव पुनः वदन्ति ते, इदानीम् अस्य प्राणाः गताः, अयं निर्गतः इति। एवं यदा वदन्ति तदा कदा गतः, कथं गतः, किम् इति कथं केपि तत्र द्रष्टुं तु न शक्नुवन्ति, परन्तु लक्षणैः एवम् अवगन्तुं शक्नुवन्ति। अन्ततो गत्वा देहः तु तत्र पतितः भवति। यं देहमधिकृत्य एतावता सर्वेषाम् आत्मीयता आसीत्, यं देहमधिकृत्य सर्वेषां तत्र पूज्यभावः आसीत्, यं देहमधिकृत्य सर्वः अपि व्यवहारः आसीत्, इदानीं सः देहः शीघ्रमेव गृहात् बहिः नेतव्यः। एतस्य अन्तिमक्रिया समापनीया। भूसमाधिः वा जलसमाधिः वा अग्निसमाधिः वा अन्ततो गत्वा यस्य या प्रक्रिया तदनुसारं सः तत्र व्यवहरति। अतः उच्यते
सुभाषितमस्ति धनानि भूमौ पशवश्च गोष्ठे भार्या गृहद्वारि जनाः श्मशाने देहश्चितायां परलोकमार्गे अनन्तरं किम् कर्मानुगो गच्छति जीवयेता यदा मरणं प्राप्नोति तदा तस्य सर्वापि सम्पत्तिः गृहं धनं पशवः कुत्र भवन्ति गोष्ठे गोशालायां सर्वं तत्रैव तिष्ठति भार्या अधिकाधिकं गृहद्वारपर्यन्तम् आगच्छति महिलाः श्मशानं न गच्छन्ति अनन्तरं किम् अनन्तरं जनाः ये सन्ति सम्बन्धिनः ते नयन्ति तेऽपि कियत्पर्यन्तम् आगच्छन्ति श्मशानं यावदेव अनन्तरं यः देहः यस्मिन् एतावान् अभिमानः सः देहः अपि कियत्पर्यन्तं देहश्चितायां केवलं चितापर्यन्तम् एव अनन्तरं देहः अपि निर्गच्छति इत्युक्ते धनं पशवः सम्पत्तिः परिवारजनाः पत्नी गृहस्य सर्वे सदस्याः सर्वे त्यक्ताः अन्ततो गत्वा गृहात् बहिः ये सम्बन्धिनः ते अपि त्यक्ताः अन्ततो गत्वा यस्मिन् देहे एतावान् अहङ्कारः सः देहः अपि त्यक्तः पुनः अन्ततो गत्वा गमनं कस्य जीवात्मनः जीवस्य अतः जीवः कर्मानुगः कर्म अनुसारं गच्छति इति कर्मानुगः स्वकर्मानुसारं सः अग्रे यात्रां करोति अतः यः प्रश्नः आसीत् येयं प्रेते विचिकित्सा नराणाम् इत्यादि तस्य अत्र उत्तरमस्ति एवं कः कुत्र गच्छति एतस्य उल्लेखस्य आशयः कः इदानीं जीवति सति वयम् अस्माकं स्वरूपं स्पष्टतया अवगच्छामः अयं देहः कथञ्चित् अपि नास्ति एव इत्युक्ते देहः तु आगच्छति गमिष्यति गच्छति अर्थात् आगमपायी अस्ति आत्मा एव सत्यम् इति एवं आत्मनः पृथक् देहस्य अस्तित्वं बोधयितुमेव एतत् प्रकरणमस्ति वयं मन्त्रं दृष्टवन्तः अस्य विश्रंसमानस्य शरीरस्थस्य देहिनः देहात् विमुच्यमानस्य किमत्र परिशिष्यते इति अस्य शरीरस्थस्य देहात् विमुच्यमानस्य विश्रंसमानस्य देहिनः किम् अत्र देहात् विमुच्यमानस्य किम् अत्र परिशिष्यते अर्थात् यदा देहं त्यक्त्वा जीवः अग्रे यात्रां करोति अग्रे गच्छति शरीरे विद्यमानः अयम् आत्मा जीवः यः देही इति उच्यते देहे विद्यमानः एतस्य देहिनः देहात् विमुच्यमानस्य यदा देहात् बहिर्गच्छति देहं त्यक्त्वा गच्छति तदा अत्र अस्मिन् देहे किं तिष्ठति न किमपि तिष्ठति इति इदानीं
विस्तृतम् अर्थं पश्यामः। भाष्यम्। पदसः अर्थः दृष्टः आसीत् खलु? अस्तु, तर्हि साक्षात् भाष्यं पश्यामः। अस्य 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 शरीरस्थस्य आत्मनः शरीर शरीरस्थस्य आत्मनः विस्रंसमानस्य संसमानस्य अवस्रंसमानस्य भ्रंशमानस्य अपसंसमानस्य भ्रंशमानस्य देहिनः देहवतः देहिनः देहिनः देहवतः विस्रंसन शब्दार्थम् आह विध्वंसनं शब्दार्थमाह देहाद्विमुच्यमानस्य इति। देहाद्विमुच्यमानस्य इति किम् अत्र परिशिष्यते? अत्र परिशिष्यते प्राणादिकलापे न किञ्चन परिशिष्यते। प्राणादिकलापेन किञ्चन परिशिष्यते। अत्र देहे अत्र देहे पुरस्वामिनः विद्रवणे इव। पुरस्वामिनः विद्रवण इव तत्र सन्धिविच्छेदं कुर्मश्चेत् विद्रवणे इव। पुरवासिनां यस्य आत्मनोपगमे पुरवासिनां यस्य आत्मनोपगमे क्षणमात्रात् कार्यकरणकलापरूपं सर्वमिदं क्षणमात्रात् कार्यकरणकलापरूपं सर्वमिदम् अत बलं विध्वस्तं भवति विनष्टं भवति। अत बलं विध्वस्तं भवति विनष्टं भवति। सः अन्यः सिद्धः अन्यः सिद्धः अस्य। इदानीं प्रतिपदं व्याख्यानं करोति भगवान् भाष्यकारः। अस्य अस्य इत्युक्ते शरीरस्थस्य यः शरीरे विद्यमानः अस्ति। शरीरे विद्यमानः इत्युक्ते शरीरे विद्यमानत्वम् यदि पश्यामः तर्हि स्थूलदेहः इति शरीरम् इति प्रथमम्। एतस्मिन् स्थूलदेहे सूक्ष्मदेहः अपि अस्ति। सूक्ष्मदेहे पंचज्ञानेन्द्रियाणि पंचकर्मेन्द्रियाणि मनः बुद्धिः पंचप्राणाः एते सर्वे सूक्ष्मदेहे सन्ति। परन्तु यथा वयम् एतावता प्रतिप्रकरणम् अवगतवन्तः, स्थूलदेहः तु स्वभावतः जडकार्यमेव, जडस्य कार्यं भौतिकमस्ति। सूक्ष्मदेहः अपि स्वभावतः जडमेव अस्ति, भूतभौतिकमेव अस्ति, पंचभूतानां कार्यमस्ति। अतः अत्र चेतनत्वं यदस्ति तच्चेतनत्वं आत्मनः चेतनत्वम् अस्ति। अतः आत्मनः चेतनत्वम् अधिकृत्य एव सूक्ष्मदेहे चेतनता, सूक्ष्मदेहस्य चेतनताम् अधिकृत्य स्थूलदेहे चेतनता। अतः उत्तरोत्तरं यदा विचारः क्रियते तदा अन्ततो गत्वा चेतनम् इति तदेव आत्मा, तदेव ब्रह्म इति। अतः चेतनं यदस्ति तत् इदानीं मूलमस्ति, तदेव। एतस्मात् कारणात् एतत् चेतनत्वम् अपि एतस्मिन् देहे अनुभूयते। अतः अयम् आत्मा अपि चेतनः ब्रह्म परमात्मा उपाधि दृष्ट्या देहे वर्तते इति उच्यते।
अतः अस्य इत्युक्ते शरीरस्थस्य आत्मनः। इदानीं तु जीवः गमनागमनं करोति, अतः जीवस्य गमनागमनत्वं, पुनः विचारेण आत्मनः गमनागमनत्वं किम् इति एतत् त्रयमपि पृथक् अस्ति। तत् प्रकरणानुगतं, तदनुसारं वयं पश्यामः। अत्र तु जीवः गमनागमनं करोति, कर्मानुगः जीवः कर्मानुसारं गच्छति, तस्य इदानीम् आदौ अवलोकनं कुर्मः। अतः अस्य अर्थात् शरीरे विद्यमानस्य शरीरस्थस्य आत्मनः विश्रंसमानस्य इत्युक्ते किम्? विश्रंसमानः इत्युक्ते अवस्रंसमानः। अवस्रंसमानः इत्युक्ते भ्रंशमानः। अवशंसमानस्य भ्रंशमानस्य, अवशंसमानः भ्रंशमानः इत्युक्ते किम्? अत्र संसरणं सरति इति। यथा मुष्टिकायां सिक्ता स्वीकृता भवति, अनन्तरं सा सिक्ता मन्दं निस्सरति, न तिष्ठति। उत जलं स्वीकृतं, तज्जलं निस्सरति, पतति। अतः क्षणं क्षणं कृत्वा संपूर्णतः निर्गमनम्। देहात् यदा जीवः प्रस्थानं करोति तदा सडन्ली गच्छति इति नास्ति। इत्युक्ते गमनात् पूर्वं सः स्वीयं सम्पूर्णं संसारमपि नयति। इत्युक्ते इन्द्रियाणि प्रथमतया गच्छन्ति, अतः मरणात् पूर्वम् अस्माभिः अवगतं स्यात्। श्रवणशक्तिः गच्छति, अवलोकनशक्तिः गच्छति, स्पर्शशक्तिः गच्छति, स्वादग्रहणशक्तिः गच्छति, घ्राणशक्तिः गच्छति। एकैका शक्तिः किं निर्दिशति? एकैकस्य इन्द्रियस्य गमनम्। अन्ततो गत्वा तस्य प्राणाः गच्छन्ति, इत्युक्ते श्वसनमपि निर्गच्छति। यदा श्वसनं निर्गच्छति, श्वसनं यावत् शरीरे किञ्चित् वा औष्ण्यं तिष्ठति। श्वसनं यदा निर्गच्छति तदा तस्य प्राणाः, अग्निः इत्यादिकं सर्वम्, इत्युक्ते सर्वतत्त्वानि शरीरात् निर्गच्छन्ति। परं यथा चुल्यां स्थापितं पात्रं चुल्याः स्थगनं कृत्वा बहिः पात्रं स्थापयामः, तदा तस्य अग्नेः अग्निस्पर्शस्य औष्ण्यं किञ्चित् कालं तिष्ठति। तथैव देहे औष्ण्यमपि किञ्चित् कालं तिष्ठति। अन्ततो गत्वा तद् औष्ण्यं सम्पूर्णतः निर्गच्छति, देहः पूर्णतः शीतलः भवति। अन्ततो गत्वा तस्य देहस्यपि ज्वालनं क्रियते, देहस्यपि क्रियाः भवन्ति। आहत्य एतेन प्रकारेण प्राणानां गमनमिति निर्दिश्यते। अतः तदर्थं धातुप्रयोगः कृतः विश्रंसनम्, अर्थात् भ्रंशनम्। विश्रंसमानस्य भ्रंशमानस्य, कस्य इत्युक्ते देहात् आत्मा निर्गच्छति। आत्मा इत्युक्ते प्राणाः निर्गच्छन्ति। अत्र प्राणाः इत्येव अस्माभिः प्रथमं ग्रहीतव्यं, यतोहि प्राणान् एव ग्रहीतुं शक्नुमः, आत्मानं ग्रहीतुं न शक्नुमः। अतः आत्मा एव प्राणरूपेण, तस्मात् प्राणाः निर्गच्छन्ति। तस्य देहिनः देहवतः, अर्थात् देहवतः देहिनः अस्य शरीरस्थस्य विश्वसमानस्य, अर्थात् यदा अयमात्मा
निर्गच्छन् भवति तदा। अत्र देहात् विमुच्यमानस्य इति पुनः उल्लेखः कृतः अस्ति। भगवान् भाष्यकारस्य कथनमस्ति, यद्यपि उक्तं तथापि अत्र स्पष्टतां कर्तुं श्रुतिः स्वशब्देनैव इतोपि स्पष्टतया सूचयति। विश्रंसमानः इत्युक्ते विश्रंसमानस्य अयम् अर्थः इत्युक्ते जीवः आत्मा देहात् यदा निर्गच्छति, गमनं करोति, देहं त्यक्त्वा यदा प्रस्थानं करोति इति। अतः विश्रंसन शब्दार्थम् आह श्रुतिः। आह इत्युक्ते कः? आह श्रुतिः। देहात् विमुच्यमानस्य इति। यदा देहात् प्रस्थानं करोति, निर्गमनं करोति, यदा निर्गमनं करोति अनन्तरं देहे किम् अवशिष्यते? केवलं देहस्य समीपे विद्यमानानां रोदनम् अवशिष्यते। यदा सर्वे रोदनं कुर्वन्ति पत्नी पुत्रादयः, तदा सः उत्थाय किमपि वदति, अरे रे रोदनं मास्तु, न करोतु इति। पूर्वं वदति स्म, इदानीं वदति। पूर्वम् आश्वासनं ददाति स्म, इदानीम् आश्वासनं ददाति। पूर्वम् उत्थाय सेवां करोति स्म, इदानीं सेवां करोति। अतः किमर्थं? यतोहि तत्र किमपि न अवशिष्यते। यदस्ति तत् केवलं मृद्मात्रमेव अस्ति, मृत्तिका एव तिष्ठति। अतः उच्यते उपनिषत्सु मृत्तिकेत्येव सत्यम्। हे श्वेतकेतो, मृत्तिका मात्रमेव अस्ति, मृत्तिकेत्येव सत्यम् इत्युक्ते किम्? तस्य अर्थं बोधयति। किमत्र परिशिष्यते अर्थात न किमपि परिशिष्यते इति पारिशेषिक न्यायः। किमत्र परिशिष्यते? पारिशेषिक न्यायेन उच्यते न किमपि इत्यर्थः। किमपि न परिशिष्यते इत्युक्ते प्राणादिकलापे न किंचन परिशिष्यते। प्राणादिकलापे, प्राणादिकलापः अस्ति, प्राणादिकलापः अस्ति, क्रियाकलापः। कलापः इत्युक्ते प्राणनम, अपान क्रिया, व्यान क्रिया, उदान क्रिया, समान क्रिया। यत् किमपि पीतं भुक्तं अशितं तस्य पाचन क्रिया, दहन क्रिया। तदर्थं देहस्य अर्थात यथा इंद्रियाणां कर्मेन्द्रियाणां ग्रहण क्रिया, गमन क्रिया, ज्ञानेन्द्रियाणां घ्राणादि क्रिया न किमपि कलापम् अस्ति। कलापम् इत्युक्ते कार्यं किमपि नास्ति तस्य, न किमपि तत्र तिष्ठति। प्राणादि कलापे न किंचन परिशिष्यते, किमपि नैव तिष्ठति, नावशिष्यते। कुत्र? अत्र देहे। दृष्टान्तं ददाति, यथा पुरस्वामिनः विद्रवणे इत्युक्ते नगरस्य स्वामी यदा, नगरस्य राजा यदा दिवंगतः भवति तदा राज्यमपि छिन्नं भिन्नं भवति। पुरस्य स्वामी यदा गतः भवति, पुरं त्यक्त्वा यदि निर्गतः पुरस्य स्वामी, तर्हि तस्य पृष्ठतः प्रजाः अपि निर्गच्छन्ति। पुरमपि तथैव, गृहं सर्वं तथैव तत्र त्यक्तं भवति। अत्र तु अस्माकं समीपे दृष्टान्तमस्ति। रामः यदा अयोध्यातः बहिर्गच्छति तदा प्रजाः अपि रामस्य पृष्ठतः, यतोहि सः एव मूलतः, तत्रैव प्राणाः सर्वेषाम्। एवमेव कृष्णः यदा मथुरां त्यक्त्वा गच्छति तदा मथुरायाः सर्वेपि कृष्णस्य पृष्ठतः एव गच्छन्ति। पुरस्वामी यदा गच्छति तदा पुरे श्रीः, ऐश्वर्यं, वैभवं किमपि न तिष्ठति। तथैव एतस्मिन् पुरे देहे तो पुरस्वामिनः विद्रवणे इव यथा तस्य गमने सति किं भवति? पुरवासिनां यस्य आत्मनः उपगमने, पुरस्वामिनः विद्रवणे पुरवासिनाम् इव, तत्र अर्धविरामः करणीयः। इत्युक्ते
पुरस्वामिनः विद्रवणे यथा पुरवासिनां स्थितिः भवति तथैव यस्य आत्मनः उपगमे अयम् आत्मा यस्य अस्य आत्मनः गमने सति निर्गमने सति क्षणमात्रात् कार्यकरणकलापरूपं सर्वमिदं हतबलं विध्वस्तं भवति विनष्टं भवति। क्षणमात्रादेव अर्थात् क्षणमपि तत्र अपेक्षितं न भवति। प्राणाः एकवारं प्रस्थिताः अनन्तरं सर्वं समाप्तं, सम्पूर्णकलापाः समाप्ताः। अतः क्षणमात्रात् क्षणेव कार्यकरणकलापरूपम् अर्थात् कार्यं करणं साधनं यदस्ति तेषां सर्वेषां साधनानाम् उपयोगः तद्रूपं यत्किमपि अस्ति सर्वाः अपि क्रियाः तत्र सर्वमिदं हतबलं भवति। अर्थात् हतं बलं यस्य इति सः हतबलः हतं हतबलम् इत्युक्ते शक्तिः न भवति, किञ्चिदपि देहे शक्तिः नास्ति। अतः तस्मिन् देहे तत्र वायुः नास्ति इति नास्ति। भवन्तः सम्भाषण शिबिरे बहुवारं पाठितवन्तः स्युः सर्वत्र इति प्रयोगे वायुः कुत्र अस्ति, वायुः सर्वत्र अस्ति। तथैव जलमपि सर्वत्र अस्ति। यदा कश्चन पृच्छति कथं सर्वत्र अस्ति तदा H2O सर्वत्र अस्ति खलु इति अस्माभिः उच्यते। आकाशः कुत्र अस्ति, सर्वत्र अस्ति। एवं पश्यामः चेत् एतस्मिन् देहे एतानि पंचभूतानि सन्ति उत न सन्ति? सन्ति एव। पंचभूतानि सन्ति चेदपि एकस्यपि भूतस्य तत्र कार्यं नास्ति। वायुः अस्ति, प्राणनं नास्ति। अग्निः अस्ति, औष्ण्यं नास्ति। सर्वमपि अस्ति, विद्यते। अतः तस्य एतत् सर्वमिदमपि अर्थात् येन हस्तेन कार्यं करोति स्म तस्मिन् हस्ते शक्तिः नास्ति। याभ्यां चक्षुर्भ्यां सः पश्यति स्म तत्र शक्तिः नास्ति। कर्णाभ्यां यथा सः शृणोति स्म तथा श्रोतुं शक्तिः निर्गता। शरीरस्य स्पर्शद्वारा यथा अवगन्तुं शक्नोति स्म तथा इदानीं किमपि अवगन्तुं न शक्नोति। इत्युक्ते सर्वमिदं तस्य हतबलं भवति, निःशक्तं भवति, शक्तिरहितं भवति, विध्वस्तं भवति। विध्वस्तं भवति इत्युक्ते सर्वं नष्टं, न किमपि तत्र। अतः विध्वस्तम् इत्युक्ते विनष्टं भवति। विनष्टं भवति इत्युक्ते एतद् विचारं कुर्मः चेत् अत्र किमवगम्यते? सः अन्यः सिद्धः, सः अयम् आत्मा देहात् पृथक् इति सिद्धः अभवत् खलु इति एतदेव श्रुतेः। अत्र कार्यमासीत् बोधयितुम् अस्माकमेव दृष्टान्तम् उक्त्वा। पश्यन्तु, वेदान्तशास्त्रे इयमेव मीमांसा प्रवर्तते। विशिष्य सर्वत्र एतस्यैव मीमांसा क्रियते। इत्युक्ते देहे यदा विद्यते कार्यं करोति, यदा कार्यं करोति तस्य कर्माणि भवन्ति, कर्माणि भवन्ति, तानि कर्माणि एव तस्य अग्रिमजीवनाय पुनः प्रयुङ्क्ते तदर्थम्। अतः तदनुसारमेव सः देहं त्यक्त्वा पुनः सः अग्रे यात्रां करोति। अतः देहे विद्यमानस्य अस्य पुनः तदनुसारम् एतस्य देहस्य संस्काराः क्रियन्ते। षोडश संस्काराः भवन्ति। जन्म संस्कारः इति यदा भवति अन्ततो गत्वा तस्य अन्तिमक्रिया मरण संस्कारः अपि भवति। मध्ये अन्येपि संस्काराः बहवः सन्ति। एतत् सर्वं तत्र तस्य संस्कारः, संस्करणम्। एतत् पश्यामः चेत् शास्त्रेषु किमर्थं किं किं तस्य तदर्थं सर्वे उपायाः दृष्टाः। अन्ततो गत्वा अयं जीवः यदा गतिं करोति, कुत्र गच्छति, किं प्राप्नोति, कीदृशम्, अतः 84 लक्ष तस्य योनिः इति निर्दिश्यते। तत्र तत्र कर्मानुसारं प्राप्नोति लोकं। तदनुसारं तेषां योनिनां सर्वेषामपि
निर्दिष्टं लोकमपि लोकाः सन्ति तदनुसारं लोकान् प्राप्नोति सर्वलोकं वा मृत्युलोकं वा प्राप्नोति अन्यलोकं वा प्राप्नोति गमनागमन इत्यादिकम् एतदेव सर्वं शास्त्रेषु उच्यते तेषु पुनः मुक्तः कथं भवति अतः मुक्तिनिमित्तमेव मीमांसा क्रियते अतः वेदांत शास्त्रे वस्तुतः एतस्येव देहस्य आत्मनः देहः आत्मा देहात् पृथक् इति मीमांसा क्रियते अतः पश्यामः तर्हि सर्वेषां केवलं लोकायतिकान् विहाय यतो हि लोकायतिकाः ये सन्ति ते एव देहः एव आत्मा इति वदन्ति विरोचन वंशजाः सर्वे प्रायः एतस्मिन् लोके सर्वे विरोचन वंशजाः एव सन्ति देहमेव विचिन्त्य चिन्तयन्ति अन्यत् सर्वं वदन्ति परन्तु देहः तेषां कृते प्रथमम् एवं सर्वशास्त्रेषु देहः आत्मा द्वयोः पृथक्त्वम् इति वेदान्तशास्त्रस्य विषयः अस्ति अतः मुक्तिः इति कथम् इत्यादिकं मोक्षशास्त्रं सम्पूर्णं तत्र विविच्यते भागवते अपि उच्यते एतावदेव जिज्ञास्यं तत्त्वजिज्ञासिनः तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा यदा भागवतम् इत्युक्ते भागवतस्य सूक्ष्मरूपवर्णनं यदा भवति लघु लघु भागवतं यदा उच्यते कतिचन श्लोकैः यदा निर्दिश्यते तदा अन्ते एषः श्लोकः उच्यते एतावदेव जिज्ञास्यं कैः जिज्ञास्यं तत्त्वजिज्ञासुनः तत्त्वजिज्ञासुनात्मनः कथं ज्ञातव्यम् अन्वयव्यतिरेकाभ्याम् अन्वयव्यतिरेकाभ्यां किम् अन्वयद्वारा व्यतिरेकद्वारा अर्थात यह सर्वत्र अस्ति तस्य तत्र अन्वयः यह सर्वत्र नास्ति सः व्यतिरेकी भवति यथा देहे आत्मनः व्याप्तिः अनन्तरं यावान् आत्मा जीवः अस्ति देहस्य कार्यम् अस्ति जीवः आत्मा यदा निर्गतः देहस्य कार्यं नास्ति अतः एतदस्ति आत्मनि सति देहस्य अस्तित्वम् इति अन्वयः जीवे निर्गते सति देहस्य अनस्तित्वम् इति व्यतिरेकः अतः अन्वय व्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा यः इत्युक्ते अयम् आत्मा सर्वत्र अस्ति सर्वत्र स्यात् सर्वत्र भवेत् सर्वदा भवेत् अतः अयम् आत्मा एव ज्ञातव्यः अस्ति तदर्थम् उच्यते अन्वय व्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा इति एतावदेव जिज्ञास्यम् अस्माभिः तत्त्वजिज्ञासुनात्मनः अस्तु ब्रह्मसूत्रस्य प्रथमं सूत्रमपि किमस्ति अथातो ब्रह्म जिज्ञासा भगवान् वेदव्यासः वदति अथ अतः अर्थात् किं करणीयं ब्रह्म जिज्ञासा करणीया अथ इति कथनस्य तात्पर्यं किम् एतावत् भवद्भिः ज्ञातं खलु इतः परम् एतत् करोतु तस्य अर्थः एतावत् भवद्भिः ज्ञातम् इत्युक्ते वेदाः अधीताः वेदार्थः अवगतः कथं कर्माणि कर्तव्यानि इति अवगतम् एतत् सर्वं भवद्भिः दृष्टम् इत्युक्ते जैमिनी मीमांसा भवद्भिः ज्ञाता कृता मीमांसा कृता जैमिनी मीमांसा किमस्ति कर्म मीमांसा अस्ति कर्म मीमांसा अनन्तरं यदा कर्माणि कुर्वन् बोधः अभवत् कः बोधः इत्युक्ते
बोधः इत्युक्ते परीक्ष्य लोकान् कर्मचितान् ब्राह्मणः निर्वेदमायात्। प्रत्येकमपि मनुष्यः ब्राह्मणः ब्रह्मजिज्ञासुः लोकान् परीक्ष्य सम्यक् सर्वेषां लोकानां परीक्षणं करोति। अन्ततो गत्वा लोकान् परीक्ष्य किम् अवगच्छति? आब्रह्मभुवनान् लोकाः पुनरावर्तिनः इति अवगतम्। इत्युक्ते न तत्र मोक्षः नायं मोक्षः इति। किमर्थम्? नास्ति अकृतः कृतेन, कृतेन कर्मणा अकृतं मोक्षं नास्ति एव इति। अकृतः मोक्षः न वर्तते इति। अर्थात कर्म द्वारा सर्वलोकानां प्राप्ति संभवति, कर्म द्वारा मोक्ष प्राप्ति न संभवति इति सम्यक् परीक्षणं कृतं। सम्यक् परीक्षणं कृतं चेत् सः साधन चतुष्टयं प्राप्नोति। किं प्राप्नोति? साधन चतुष्टयं किं स्मर्यते? विवेकः, वैराग्यः, षड् सम्पत्तिः, मुमुक्षुत्वम्। साधन चतुष्टयं यदा साधन चतुष्टय संपन्नः भवति तर्हि अथ साधन चतुष्टय संपन्नतानन्तरं किं करणीयं? ब्रह्म जिज्ञासा करणीया इति उच्यते खलु। अर्थात ब्रह्म जिज्ञासा करणीया इत्युक्ते एतत् सर्वं किम् अस्ति तस्य वास्तवं ज्ञातव्यम् इति। अतः भगवान शंकराचार्यः यथा लघु लघु ग्रन्थान् श्लोकबद्धान् कृतवान् अस्ति तथैव तस्य 100 श्लोकाः अपि 100 श्लोकानामपि कश्चन एकः ग्रन्थः अस्ति। तत्र एकः श्लोकः अस्ति अस्माभिः बहु सम्यक् स्मरणीयः। देहस्त्रीपुत्रमित्रानुचर हयवृषास्तोष हेतुर्ममेत्थम् सर्वे स्वायुर्नयन्ति प्रथितमलमपि मांसमीमांसयेह एते जीवन्ति येन व्यवहृति पटवो येन सौभाग्यभाजः तं प्राणाधीशमन्तरगतममृतममुं नैव मीमांसयन्ति। कथम् अस्माकं सर्वेषां वैचित्रं विचित्रता अस्ति। किं मीमांसयामः? देहं मीमांसयामः, देह संबंधिनम अपि मीमांसयामः। स्त्री देह संबंधी न के स्त्री पुत्र मित्र अनुचराः अन्ये के हयः वृषाः इत्युक्ते अश्वाः। अश्वाः इति कथनेन अश्वाः गजाः अथवा वर्तमाने कार्यानं स्कूटर यानं वेद सर्वम् अश्वरूपं गजरूपमेव। गृहम् इत्यादिकं सर्वं तोषहेतुः तोषणाय सन्तुष्ट्यर्थं यत्किमपि साधनमस्ति तत्सर्वं मम इत्थम्। एते सर्वे मम एवं इत्थं सर्वे स्व आयुर्नयन्ति इति विचारयन्तः एव सर्वे स्वस्य आयुर्नयन्ति इत्युक्ते कालं क्षपयन्ति अन्ततो गत्वा वृद्धाः भवन्ति गच्छन्ति। प्रथितम् अलमपि मीमांसयेह। वस्तुतः एतत् सर्वं किमस्ति? सर्वमपि अलमस्ति। मीमांसायाः विषयः अस्ति एतत्। परन्तु एते जीवन्ति येन व्यवहृति पटवः। येन आत्मना एते व्यवहृति पटवः जीवन्ति। व्यवहार कुशलिनः सन्तः एते व्यवहारं सर्वं कुर्वन्ति। येन सौभाग्यभाजाः अर्थात् सौभाग्यं येन यस्मात् येन आत्मना एतेषाम् एतत् सौभाग्यम् अस्ति तं प्राणाधीशं प्राणानामपि अधीशम् आत्मानं तं स्वात्मानं अंतर्गतं कुत्र वर्तते? स्वस्मिन्नेव अस्ति। परन्तु तम् अमृतम् अमुं नैव मीमांसयन्ति। अस्य मीमांसाम् एते न कुर्वन्ति। तात्पर्यं किम्?
अयमेव मीमांसा श्रुतिः अत्र मीमांसां कारयति एकैकं मत्स्य विश्वं समानस्य। एकवारं मन्त्रम् उच्चारयन्तु। अस्य विश्वं समानस्य विश्वं समानस्य शरीरस्थस्य देहिनः शरीरस्य शरीरस्य देहिनः देहाद्विमुच्यमानस्य देहाद्विमुच्यमानस्य किमत्र परिशिष्यते किमत्र परिशिष्यते एतद्वै तत्। एतद्वै तत् एवम् अस्माकम् अनुभूतिः कथम् अभवत्? देहात् प्राणाः गच्छन्ति। अस्य विमुच्यमानस्य इत्युक्ते प्राणस्य इत्यर्थः अभवत्। अत्र प्राणाः सन्ति न सन्ति उत, अतः लोके एतत् प्रसिद्धम् यत् प्राणाः सन्ति तावत् व्यक्तिः जीवति। गते प्राणे सः मृतः इति उच्यते। एवं चेत् प्राणाः एव दृश्यन्ते, चेतनं ब्रह्म तु न दृश्यते। तर्हि चेतनं जीवन प्रदाता इति कथम् उच्यते? प्राणाः एव जीवन प्रदातारः खलु। प्राणाः सन्ति जीवनम् अस्ति, प्राणाः न सन्ति जीवनं नास्ति इत्येव वक्तव्यं खलु। प्राणापानयोः मध्ये स्थित्वा किंचन चेतनं संचालनं करोति इति तु न दृश्यते। प्राणस्य तु प्रत्यक्षम् अर्थात् सर्वेषाम् अनुभवः भवति। अतः प्राणेभ्यः एव जीवति इति मन्तव्यम् इति तात्पर्यं केषाञ्चन इति कश्चन वदति, अथवा अस्माकं मनस्यपि एवं प्रश्नः भवितुमर्हति। तदा श्रुतिः वदति न, एतदेवं नास्ति। श्रुतिः वदति एषा अयोग्या धारणा अस्ति अस्माकं सर्वेषां। यदि वयम् एवं धारयामः तर्हि अवास्तविकम् एतत्। अज्ञानिनां भ्रमः एव यत् प्राणापानाभ्यां जीवति इति कथनम्, न तु प्राणेन, अर्थात् प्राणेन अपि न जीवति। प्रश्नोपनिषदि उच्यते यत् परमात्मना तथा विचारितं यत् अहं तथा सृजामि, यत् यस्य प्रवेशेन अहं प्रविष्टः यस्य निर्गमनेन अहं निर्गतः इव भवामि। एवं सर्वेषां मनस्सु भवतु इति विचार्य परमात्मना प्राणः रचितः, प्राणानां रचना कृता। वस्तुतः प्राणेभ्यः अपि पृथक् एव आत्मा, अर्थात् परमात्मा एव प्राणान् रचयति। अनन्तरं यदा परमात्मा सृष्टिं करोति तदा परमात्मा एव अस्ति। परमात्मना किं करणीयं, कुत्र किं करणीयम्? अतः यदा परमात्मा सृष्टेः रचनां करोति तर्हि तत् सृष्ट्वा तदेव अनुप्राविशतु, तस्मिन् तदेव प्रवेशं करोति। तर्हि कथं प्रवेशं कुर्यात्, कुत्र कुर्यात्? अहमेव सर्वत्र अस्मि चेत् अहं कुत्र प्रवेशं करिष्यामि? अतः परमात्मा न एवं देहम् इत्यादिकं विरिच्य प्राणरूपेण प्रवेशं करिष्यामि। अनन्तरं यदा प्राणः मम निर्गमनम् इत्युक्ते किं? प्राणः यदा निर्गच्छति तदा निर्गमनम्। एवं चेत् वास्तविकता किम् अभवत्? वास्तवं तु परमात्म ब्रह्म चैतन्यं सर्वव्यापकं सर्वत्र अस्ति। अतः सर्वत्र अस्ति चेत् परमात्मा ततः एवं इतस्ततः अपि भवितुं नार्हति। भवितुम् अर्हति इत्युक्ते रिक्तं स्थानम् अस्ति, तत्र परमात्मा अस्ति। परमात्मा सर्वत्र अस्ति, अतः सर्वत्र ठसोठस् परमात्मा अस्ति, पूर्णम्। एवं चेत् परमात्मा कुत्र गच्छति, कुत्र प्रवेशं करोति? अतः परमात्मा स्वमायया किं करोति?
उपाधिं विरचति, तत्र प्रवेशमपि करोति, ततः निर्गमनमपि करोति इति अस्माभिः ज्ञातव्यं भवति। तदेव श्रुतिः अग्रिममन्त्रद्वारा निरूपयति। अत्र भाष्ये संगतिः अस्ति, संगतिं पश्यामः प्रथमम्। स्यान्मतं प्राणापानाद्यपगमात् एव ज्ञान मतं प्राणापानाद्यपागमादेव प्राणापानादि अपगमात् एव प्राणापानादिअपगमादेव इदं विध्वस्तं भवति, इदं विध्वस्तं इदं विध्वस्तं भवति न तु तद्व्यतिरिक्तात्मापगमात्। न तु न तु तद्व्यतिरिक्तात्मात् प्राणादिभिः एव हि मर्त्यः जीवति इति। प्राणादिभिः एव जीवति मर्त्यो जीवति इति। न एतदस्ति न एतदस्ति न एतदस्ति स्यात् मतम् इत्युक्ते कदाचित् एवं कस्यचित् चिन्तनं भवितुम् अर्हति। एवं मतं स्यात् किं प्राणापानाद्यपगमादेव इदं विध्वस्तं भवति, अर्थात् देहात् प्राणादयः यदा निर्गच्छन्ति तस्मात् प्राणाः इति बहुवचने प्रयोगः भवति। प्राणाः इत्युक्ते प्राणन इति क्रियया सह अन्यानि चत्वारि अपि तत्र संयुक्तानि भवन्ति। प्राणः, अपानः, व्यानः, उदानः, समानः, सर्वे मिलित्वा प्राणाः। अतः प्राणाः इति बहुवचने प्रयोगः भवति। इत्युक्ते प्राण अपानादि अपगमादेव इदं विध्वस्तं भवति इति केषाञ्चन मतमस्ति। न तु तद्व्यतिरिक्तात्मनापगमात्, अर्थात् तद्व्यतिरिक्तम् आत्मा निर्गच्छति तस्मात् विध्वस्तं भवति इति नास्ति। विध्वस्तं कदा भवति? प्राणादिगमात् एव। प्राणादिभिः एव हि मर्त्यः जीवति। मर्त्यः इत्युक्ते मनुष्यः प्राणादिभिः एव जीवति इत्युक्ते अत्र तस्य मनुष्यस्य मृत्योः कारणमपि जीवनस्य कारणमपि प्राणादयः एव सन्ति। अतः आत्मा अत्र तदर्थं कारणं न भवति, ब्रह्म चैतन्यम् अत्र तदर्थं कारणं न भवति। अतः एवं केचन चिन्तयन्ति, केषाञ्चन एवं मतं चेत् न एतदस्ति, एवं नास्ति इति उच्यते। पश्यतु, स्यान्मतम् इत्युक्ते अत्र स्यात् इति कथनेन किमस्ति? अन्यथा सिद्धं भवति। ननु जीवु प्राणधारणे इति धातुः अस्ति, अतः जीवु प्राणधारणे इति धातु स्मरणात् शरीरस्य जीवनं नाम प्राणधारणं। शरीरं जीवति इत्युक्ते प्राणं धारयति। प्राणसंयोगश्च प्राणधारणम्, अर्थात् देहेन सह प्राणानां संयोगः इति प्राणधारणम्। देहात् प्राणानां, देहस्य प्राणानां वियोगः इति देहस्य मरणम्। एवं प्राणधारणं भवति इत्युक्ते प्राणधारणं नाम तस्य जीवनम् इति प्राणधारणं, देहेन सह संयोगः इत्यपि एवम् आहत्य प्राणधारणम् इति उच्यते। यथा कुण्डे दधिधारणं, यथा कस्मिन् पात्रे दधि धृतं, दधि रक्षितं भवति, स्थापितं भवति, दधिधारणं, तद्वत् अत्र च प्राणस्य एव हेतुत्वम्। कथं? प्राणसंयोगात्, संयोगाश्रयत्वात्, संयोगाश्रयः प्राप्तः इति। संयोगः अस्ति इत्युक्ते
पात्रे दधि संयोगः अस्ति चेत् पात्रे दधि धारणम्, पात्रे दध्ना सह संयोगः नास्ति तर्हि पात्रे दधि धारणं नास्ति। एवमेव देहे प्राणहिंसा संयोगः अस्ति अतः प्राणधारणं, वियोगः अस्ति चेत् प्राणधारणं नास्ति। एवं ज्ञातव्यम्। एवं चेत् कथम उच्यते जीवन हेतुत्वं प्राणादीनां न संभवति इति। तत्र आह तत्र अग्रे श्रुतिः वदति तदनुसारम्। अतः अग्रे पश्यामः। मंत्रम् उच्चारयामः एकवारम्। अस्य विश्रंसमान् न प्राणेन नापानेन न न प्राणेन नापानेन मर्त्यो जीवति कश्चन मर्त्यो यो जीवति कश्चन इतरेण तु जीवन्ति इतरेण तु जीवन्ति यस्मिन्नेतावुपाश्रितौ यस्मिन्नेतावुपाश्रितौ न न प्राणि प्राणेन नापानेन मर्त्यो यो जीवति कश्चन इतरेण येन तु जीवन्ति यस्मिन्नेतावुपाश्रितौ न प्राणेन न अपानेन मर्त्यः जीवति कश्चन इतरेण तु जीवन्ति यस्मिन् एतौ उपाश्रितौ। बहु सरलमस्ति। अन्वयः अपि सरलः। न प्राणेन न अपानेन मर्त्यः कश्चन जीवति यस्मिन् एतौ उपाश्रितौ तेन इतरेण तु जीवन्ति इति अन्वयः। न प्राणेन इत्युक्ते प्राणः इत्युक्ते प्राणन क्रिया, अर्थात न प्राणन क्रियया। न अपानेन न च अपानवृत्त्या। मर्त्यः इत्युक्ते मनुष्यः कश्चन कश्चित् जीवति प्राणान् धारयति यस्मिन् अर्थात संघात विलक्षणे आत्मनि। तत्र यस्मिन् यत् शब्दः सर्वनाम शब्दः आत्मनः कृते प्रयुक्तः अस्ति अर्थात संघात विलक्षणः आत्मा। तस्मिन् एतौ प्राणापानौ उपाश्रितौ अर्थात तदाधारितौ स्तः तेन संघात विलक्षणेन इतरेण अर्थात अपरेण जीवन्ति प्राणान् धारयन्ति इति अर्थः। अर्थात सामान्यः अर्थः कः मंत्रस्य? मर्त्यः मनुष्यः कश्चनपि जीवति इति प्राणान् अधिकृत्य यत् इदानीं विमृश्यते विचार्यते तत् न वास्तवम्। वस्तुतः प्राणेन अथवा अपानेन कश्चन मनुष्यः जीवति इति नास्ति। तस्य यस्य सर्वस्य जीवनं यदुच्यते तत् जीवनं केन भवति, केन संभवति इत्युक्ते अत्र प्राणापानादिकम् अपि एतस्मिन् परमात्मनि एव आश्रयं प्राप्नुवन्ति। तात्पर्यं किम्? एकमात्र अधिष्ठान चैतन्यम् एव तस्मिन् एव संपूर्णं जगत् अधिष्ठितं वर्तते। परमात्मा एव एकमात्रं परमात्मा एव अधिष्ठान चैतन्यं समष्टि रूपं तदेव व्यष्टि रूपम् अधिष्ठान चैतन्यम् आत्मा। तस्मिन् आत्मनि एतेषां सर्वेषां स्थितिः वर्तते। अतः यस्मिन् अधिष्ठान चैतन्ये एतौ उपासितौ स्तः तद एव एतेषां प्राणनम् अर्थात् प्राणनं किमस्ति? प्राणनमपि शक्तिः अस्ति। क्रियाशक्तिः, ज्ञानशक्तिः,
यथा क्रियाशक्तिः ज्ञानशक्ति इत्युक्ते क्रियाशक्ति इत्युक्ते प्राणशक्ति ज्ञान शक्ति इत्युक्ते चित् शक्ति चैतन्य शक्ति देहस्य शक्ति एवं वयं पश्यामः भाष्यं यदा पश्यामः तदा तत्र किञ्चित् एतस्य अर्थं सम्पूर्णं पश्यामः इदानीम् एतावदेव स्थापयामः ॐ पूर्णमदः पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ ಧನ್ಯವಾದ ಸ್ವಾಮಿ. धन्यवाद स्वामी.